सवितोत्पुनाच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिरापो देवीरग्रे भुवोऽग्रे भुवोऽग्र इमै यज्ञन्न यथाग्रे यज्ञपतिम् धत्तयुष्मानिन्द्रो वृणीत वृत्रतोर्ये यूयमिन्द्रमवृणेध्वम् वृत्रतोर्ये प्रोक्षितास्थाग्नये भोजुष्टम् प्रोक्षाम्यग्ने सोमाभ्यागुम् सुन्दब्धम् देव्याय कर्मणे देवयज्ञाय अवधूतकुम् रक्षोऽवधूता अराधयोदित्यास्त्वगसि प्रतित्वा पृथिवीवेत्वसि शवनमधिवानस्पत्यम् प्रतित्वादित्यास्त्वग्वे त्वग्ने स्तनोरसि वाचो विसर्जनम् देववीतये त्वा गृह्णाम्यग्रिरसि वानस्पत्यः सहितम् देवेभ्यो हव्यकम् सुशमिष विश्वेशमावदोर्जमावदद्युमद्वरदभयगुम् सङ्घातम् ज्येष्मवर्षवृद्धमधिप्रतित्वा वर्षवृद्धम् वेत्तु पराभूतकुम् रक्षः पराभूता अरातयो रक्षताम् भागोऽसि वायुर्भोति विनक्तु देवो वः सविता हिरण्यपाणिः प्रतिगृह्णातु